सोऽपि इदानीं प्रधानाचार्यरूपेण पदोन्नतः अस्ति। शीघ्रमेव तस्य कृतेपि अयम् अवसरः समुपलब्धः भविष्यति। नूनमस्य परिणामः सकारात्मकः एव भविष्यति। सम्प्रति विद्वत्सङ्गोष्ठ्याः अस्याः आधुनिकपरिवेशे संस्कृतम् इति विषयकायाः प्रवर्तनार्थं निवेद्यन्ते अस्मद्गुरुचरणाः प्रोफेसर वाई.एस. रमेश महोदयाः। कृपया विषय प्रवर्तनं कुर्वन्तु। वागीशाद्या सुमनस सर्वार्थानाम् उपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननम्। मंचस्थाः अस्याः संगोष्ठ्याः अध्यक्षाः हरिप्रसाद भारद्वाज महोदयाः, मित्रमणयः, अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरस्य निदेशकः आचार्य सुदेश कुमार शर्मा महोदयः, अस्य स्थानस्य स्थानस्य अस्य विश्वकुलगुरु दीप आश्रमस्य सर्वे सर्वाः सन्ति महान्तः साधु ज्ञानेश्वर महोदय, अन्ये च उपमञ्चं विराजमानाः संस्कृत बान्धवाः। विषयः अस्ति आधुनिकपरिवेशे संस्कृतम्। इदानीं परिवेशः अस्माभिः आरम्भे दृष्टः। एकः लघुबालकः आगत्य योगासनम् अकरोत्। पितरः यत् कर्तुं न शक्नुवन्ति तत् पुत्राः कृत्वा दर्शयन्ति। तादृशपरिवेशः इदानीम् अस्ति। अतः इदानीं परिवेशस्य सामान्यपरिभाषाम् अहम् एवं चिन्तितवान्, यत् ज्येष्ठाः कर्तुं न शक्नुवन्ति ते कनिष्ठाः कृत्वा दर्शयन्ति। अयं परिवेशः अस्ति। आधुनिकपरिवेशः योगस्येव अस्ति। यत्र क्वापि दूरदर्शनम् उद्घाटयामः, यत्किमपि धारावाहिकं पश्यामः, तत्र योगविषये, योग आसनविषये अथवा योगासनं कुर्वत्याः अथवा कुर्वतः जनस्य व्यक्तेः वयं दर्शनं कुर्मः। केवलं दर्शम् आनन्दम् अनुभवामि, कर्तुं न शक्नोमि, मादृशाः अनेके सन्ति। अतः इदानीम् आधुनिकपरिवेशः शिक्षाक्षेत्रदृष्ट्या यदि वयं पश्यामः, बहुविधं परिवर्तितमस्ति। अस्माकं देशः परिवर्तन रूपेण विकासशीलः अस्ति। अस्माकं नगरं विकासशीलमस्ति। अस्माकं प्रदेशः विकासशीलः अस्ति। मार्गाः एक्स्प्रेस् वे मार्गाः एव सन्ति। एवं परिवेशं पश्यामश्चेत् बहुविधपरिवर्तनं परितः वयं पश्यन्तः स्मः। शिक्षाक्षेत्रं तत्र NEP आगतं, नेशनल एजुकेशन पॉलिसी, राष्ट्रीयशिक्षानीतिः 2020। तस्याः 34 वर्षेभ्यः परं समागतायाः राष्ट्रीयशिक्षानीतेः उद्देश्यं बहुविधं, विपुलं, व्यापकं, पुनः आकर्षकं, परिवर्तनशीलम् अस्ति। तस्य एकैकमपि उद्देश्यं यदि वयम् अनुपालयामः तर्हि अस्माकं भारतं नवं भारतं कर्तुं वयं शक्ष्यामः। तदर्थं तत्र कालः अवधिः कल्पितः अस्ति। अस्य शताब्दस्य अथवा अस्य दशकस्य अन्तिम 2030 30-उत्तर-2000 पुनः 40-40-2000 यावत् भारतं परिवर्तनीयम्, शिक्षाक्षेत्रं परिवर्तनीयं, शिक्षा जगतः स्वरूपं परिवर्तनीयं, शिक्षकाः परिवर्तनीयाः, छात्राः विश्वनागरिकाः भवेयुः। तर्हि विश्वनागरिकस्य यद्यपि अङ्गीकारः कथनमस्ति,
तथापि प्रधानमंत्री वदति विश्वनागरिकः भवेन्नाम, परन्तु सः अस्माकं भारतीय ज्ञानं यदस्ति तेन ज्ञानेन पल्लवितः भवेत्, अन्यथा तस्य विश्व नागरिकस्य नागरिकत्वं न शेष्यते। अतः प्रथमं सः भारतीय ज्ञानेन परिचितः स्यात्, सुपरिचितः स्यात्, तदानीमेव तस्य विकासः वयं ग्लोबल सिटिजन रूपेण कारयितुं शक्नुमः। तर्हि ग्लोबल सिटिजन विश्व नागरिकत्वं कः कारयितुं शक्नोति? शिक्षकः। तर्हि शिक्षकस्य दायित्वं बहुविधम् अस्ति। अतः NEP यदि वयं पठामः 27 अध्यायाः सन्ति, तान् वयं यदि परिशीलनं कुर्मः, एकवारं न वारं वारं परिशीलनेन, असकृत् परिशीलनेन तस्य एकैकस्यापि अध्यायस्य कथनं नवं नवं भाति। क्षणे क्षणे यन्नवतामुपैति तदेव रूपं रमणीयतायाः इति या उक्तिरस्ति, सा उक्तिः अस्याः नीतेः यत् प्रतिवेदनमस्ति तत् प्रतिवेदनं पश्यामश्चेत् वयं ज्ञातुं शक्नुमः। प्रथमवारं शृणुमः न किमपि अवगच्छामः, पठामः न अवगच्छामः, परन्तु पठन्तः अवगच्छन्तः कार्योन्मुखाः भवामः तर्हि वयं परिवेशः परिवर्तितः अस्ति इति ज्ञानं प्राप्नुमः। अतः आधुनिक परिवेशः इति यत् उक्तमस्ति तत्तु बहु परिवर्तितः अस्ति। परिवेशः जनैरेव निर्मीयते। परिवेशः कदाचित् अस्माकं परोक्षे यः अस्ति सर्वशक्तिमान् देवः, तेन कदाचित् परिवेशः निर्मीयते, परन्तु वयं तन्न जानीमः। परन्तु यं परिवेशं वयं पश्यामः तत्र कारणभूताः जनाः अस्मासु एव केचन भवन्ति। अतः परिवेशः बलवान् भवति। कस्यापि परिवर्तनस्य आह्वानं करणीयं, परिवर्तनम् इच्छामः, परिवर्तनं कामयामहे, तर्हि परिवेशस्य बलम् अधिकं भवति। अतः परिवेशे इदानीम् अग्रे अस्ति संस्कृतं। भारतस्य आधुनिक परिवेशः इति यदि वयं स्वीकुर्मः, इदानीं यथा वयं पश्यामः तथा विचित्रं विचित्रं वयं द्रष्टुं शक्नुमः, नूतनं नूतनं द्रष्टुं शक्नुमः, आश्चर्यचकिताः वयं पश्यामः। परन्तु तत्र संस्कृतम् इति यदि वयम् अङ्गीकुर्मः, वदामः, तर्हि वयं संस्कृतज्ञाः अत्यन्तं भाग्यवन्तः स्मः। यतः सा नीतिः तादृशी वदति, यत्किमपि ते उक्तवन्तः, अश्वत्थामा हतः कुञ्जरः इति यथा निम्नस्वरेण उच्यते, उक्तमासीत्, तथैव अत्र संस्कृतं यद्यपि नोक्तमस्ति घण्टापथेन, भारतीय ज्ञानपरम्परा, भारतीय ज्ञानप्रणाली इति उक्त्वा संस्कृतम् अवश्यं सर्वैरपि ज्ञातव्यम् इति तत्र कथितमस्ति। अकथितं च इति सूत्रवत् अत्र तदपि अस्माभिः स्वीकरणीयमस्ति। सम्प्रदाने अपि द्वितीया भवति, अपादानेपि द्वितीया भवति, अधिकरणेपि द्वितीया भवति। एवं तत्र अकथितम् इति वत् अत्र शिक्षानीतौ संस्कृतस्य महत्त्वं, संस्कृतस्य आवश्यकता, संस्कृतेन संस्कृतिः संस्कृताश्रिता इत्याह उक्तेः तत्र उल्लेखः अस्ति। परन्तु शिक्षकानां कृते प्रधानमन्त्रिणः उपदेशः अस्ति, एतद् देशस्य सर्वोऽपि शिक्षकः दायित्वपूर्णः स्यात्। इदानीं यथा रघुवीरः उक्तवान्, अस्माकं संस्कृतभारत्याः कारणेन बहवः प्रेरिताः, वटवृक्षवत् इदानीं कार्याणि चलन्ति। अस्तु, समीचीनं, तदस्त्येव। परन्तु यत्र सार्वजनिक, यत्र विद्यालयाः, यत्र महाविद्यालयाः, यत्र विश्वविद्यालयाः, तेषु ये नियमितरूपेण कार्यं कुर्वाणाः सन्ति, तेषु अङ्गुलिगणनीयान् विहाय अन्ये सर्वे सुखं शेरति।
एतत्तु अहं सर्वदा वदामि, सर्वेषां पुरतः वदामि, अत्यन्तं कलहप्रियाः भवन्ति। अहं किमर्थं करोमि, भवान् करोतु, भवान् एव किमर्थं प्राप्नोति, अहं कथं न प्राप्नोमि। एतादृशव्याजेनैव यत् करणीयं तद् अकृत्वा यत् न करणीयं तत् कुर्वन्तः कालं यापयन्ति। अतः तत्र परिवर्तनम् आनेतव्यमस्ति, तत्र परिवेशः निर्मेतव्यः अस्ति। तदर्थं प्रधानमन्त्री एव उक्तवान् अस्ति, सर्वोऽपि शिक्षकः भारते यः कश्चनापि बाल्य अथवा विद्यालयस्तरात् आरभ्य उच्चस्तरपर्यन्तं ये शिक्षणवृत्तिं कुर्वाणः सन्ति ते सर्वेपि शिक्षकाः पञ्चभिः बिन्दुभिः अन्विताः स्युः। पञ्चबिन्दून् ते आत्मसात् कुर्युः, पञ्चबिन्दून् प्रति ते जागरूकाः भवेयुः, पञ्चबिन्दून् ते आत्मनि पुनः छात्रेषु अपि फलितान् पश्येयुः। के ते बिन्दवः? प्रथममस्ति क्रिटिकल् थिङ्किङ्ग्, गभीरं चिन्तनम् आवश्यकम्। इदानीं चिन्तनमेव नास्ति बहूनाम्, अस्माकमपि नास्ति। यावत्पर्यन्तं प्रधानमन्त्री एतद् वाक्यं नोक्तवान् तावत् पूर्वं बहूनां शिक्षकाणां चिन्तनमेव नासीत्। केवलं चिन्तनं, कार्यं करणं, वेतनं लभ्यते, सुखं जय भवति, प्रतिवर्षं शिक्षासत्रं समाप्तं भवति, पुनः सत्रम् आरभते, एवं पुनरपि मरणं पुनरपि जननं, तत् वाक्यम् अत्र फलति, वयं गच्छन्तः स्मः। परन्तु सः वदति गभीरं चिन्तनं, क्रिटिकल् थिङ्किङ्ग्। भवान् चिन्तयतु, संस्कृतम्, इदानीं वयं संस्कृते स्वीकुर्मः तद् वाक्यं, सः संस्कृतं प्रति नोक्तवान् प्रधानमन्त्री महोदय, परन्तु गभीरं चिन्तनं शिक्षकः कुर्यात् इत्युक्ते वयं संस्कृतं प्रति शिक्षकाः ये वयं स्मः, वयं चिन्तयामः कुत्र कुत्र संस्कृतं नेतुं शक्नुमः, वयं कथं नेतुं शक्नुमः, केन प्रकारेण वयं छात्रेषु संस्कृतं प्रति रागम् उत्पादयितुं, संस्कृतं प्रति आकर्षं जनयितुं, संस्कृतेन ते सम्भाषणं कर्तुं यथा शक्नुयुः तथा तादृशगतिविधीन् वयं किं किं चिन्तयितुं शक्नुमः। गभीरं चिन्तनम् अनवरतं करणीयम्। एकस्मिन् दिने उपविश्य गभीरं चिन्तनं करणेन प्रातरारभ्य रात्रिं यावत् चिन्तनेन किमपि न सेत्स्यति। गभीरं चिन्तनम् इत्युक्ते निरन्तरं चिन्तनं। तच्चिन्तनं भवानपि करोतु, छात्रेषु अपि प्रेरयतु चिन्तनाय। द्वितीयः बिन्दुः अस्ति सर्जनं, क्रिएटिविटी, सृष्टिः। भवान् सृष्टिं कर्तुं शक्नोति, नवाचारान् कर्तुं शक्नोति। यदा चिन्तयति तर्हि सृष्टिः भवति, यत्र चिन्तयति तादृशसृष्टिः भवति, यथा चिन्तयति तथा सृष्टिः भवितुमर्हति। भवान् चिन्तयतु, किं कर्तुं शक्नोमि, मम छात्रस्य विकासं कथं कर्तुं शक्नोमि, मम विद्यालयस्य विकासं कथं कर्तुं शक्नोमि, मम विकासः कथं भवितुमर्हति, मम विकासेन छात्रस्य विकासः कथं भवितुमर्हति। चिन्तनं चिन्तनं चिन्तनपुरस्सरं नवाचारः, सृष्टिः, क्रिएटिविटी भवति। तथैव छात्रमपि प्रेरयतु, किञ्चित् चिन्तयतु, चिन्तनपुरस्सरं किञ्चित् निर्मातु, सृजतु। तृतीयः बिन्दुः अस्ति क्यूरियासिटी, जिज्ञासा। जिज्ञासा मानवस्य अमृततुल्यमस्ति। यदि भवान् जिज्ञासां करोति तर्हि भवान् जीवति, 100 वर्षाणि जीवति। जिज्ञासा यस्मिन् क्षणे नष्टा भवति तस्मिन्नेव दिने भवतः मृत्युः भवति। यत्र जिज्ञासा नास्ति सः शिक्षकः नास्ति, यस्य जिज्ञासा नास्ति तस्य शिक्षकत्वं नास्ति। पश्यतु, प्रधानमन्त्रिणः एतेषु 5 बिन्दुषु, बिन्दु इति पदं वदामि, बिन्दुषु कियत् गभीरं चिन्तनमस्ति तस्य। अन्यत् किमपि नोक्तवान् सः। सम्पूर्ण 27 अध्यायानां या नीतिरस्ति, राष्ट्रियशिक्षानीतिः, तां नीतिम् एतेषु 5 बिन्दुषु सः
बोधितवान्। क्यूरियासिटी भवतः अपि स्यात्, भवद्वारा छात्रेषु स्यात्। छात्राः यावत् जिज्ञासां कर्तुं प्रेरिताः भवन्ति, किञ्चित् जिज्ञासन्ते, तर्हि तस्य छात्रस्य विकासः, तस्य विद्यालयस्य विकासः, तस्य शिक्षकस्य विकासः, तर्हि तद्वारा राष्ट्रस्य विकासः, एवं सः शृङ्खलारूपेण प्रगतिं पश्यति। चतुर्थः बिन्दुः कोलाबोरेशन्। जनः, सर्वोऽपि जनः एकाकी एव आगच्छति, एकाकी एव गच्छति, परन्तु यावत् तिष्ठति समाजे, जीवनं यापयति, तर्हि सहयोगेन विना किमपि कर्तुं न शक्नोति। एतद् वयं सर्वे जानीमः। अतः द्वयोः मध्ये प्रतिद्वन्द्वं सहयोगः आवश्यकः। स पति पत्नी भवतु, पिता पुत्रः भवतु, माता पुत्री भवतु, अथवा गुरु शिष्यौ भवतां, तर्हि द्वयोः सहयोगः आवश्यकः, द्वयोः संस्थयोः सहयोगः आवश्यकः। नो चेत् यस्य कस्यापि संस्थायाः वृद्धिर्न भवति। अन्यया संस्थया सहयोगेन यदि चलति, तर्हि सा संस्थापि वृद्धिं गच्छति, या सहयोगं ददाति सापि वृद्धिं गच्छति। अतः द्वयोर्मध्ये सहयोगः आवश्यकः। सा सहयोगभावना किं भवति? सहनाववतु सहनौ भुनक्तु इति यः मन्त्रः अस्माभिः पठ्यते, श्रूयते, तस्य भावः भवति, तात्पर्यं भवति। अतः कोलाबोरेशन् आवश्यकम्। इदानीं संयुक्ततत्त्वावधानम् इति बहुविधं वयं कुर्मः, तत्र अनेक संस्थानाम् एकमञ्चम् आनयामः इति, केवलं तत् प्रदर्शनार्थमस्ति, परन्तु वस्तुतत्त्वं किमपि न भवति। परन्तु तः वस्तुतत्त्वे दृष्टिं सारयति। कोलाबोरेशन् तादृशं स्यात्। मिलित्वा सम्भूय वयं कुर्मः, सम्भूय कुर्मः। पञ्चमः अस्ति कम्युनिकेशन्। यदि सम्प्रेषणं, जिज्ञासां कृतवान्, ज्ञानं लब्धवान्, कोलाबोरेशन् मध्येपि भवतः बहुत सहयोगः अस्ति, गभीरं चिन्तनं करोति, सम्प्रेषणं नास्ति, को लाभः? अतः सम्प्रेषणेन विना किमपि न सेत्स्यति। सम्प्रेषणम् एव एतान् चतुरः बिन्दून् प्रकाशयति। सम्प्रेषणमेव सहयोगे बलं ददाति। सम्प्रेषणमेव जिज्ञासायां शमनं करोति। सम्प्रेषणमेव गभीरचिन्तनाय भवन्तं निरन्तरं प्रेरयति। यावत् भवान् सरलं सम्प्रेषयति, तावत् भवत्प्रति लोकः आकृष्टः भवति। अतः सम्प्रेषणं करणीयम्। एते बिन्दवः वक्तुः न, वाचालस्य न, सर्वस्यापि शिक्षकस्य एते पञ्चबिन्दवः स्युः इति मान्य प्रधानमन्त्री शिक्षकपर्वणि वदति। पुनः सः छात्रेषु वदति चत्वारः बिन्दवः। अस्माकं भारतीयछात्राः इदानीं यावत् ये सन्ति, तेषु कांश्चन छात्रान् परित्यज्य बहवः छात्राः निष्क्रियाः भवन्ति। केवलं रटनं, पठनम् अथवा दृष्ट्वा लेखनं, केवलं तस्य प्रमाणपत्रप्राप्तिः, उपाधिलाभः, अग्रे अग्रे गमनं, किमपि नास्ति। अग्रे यदा आगच्छति, भवान् किं पूर्वं पठितवान्? नास्ति, गतं न शोच्यं तथैव वदति। तत्र तु सः प्रबलः अस्ति। अतः सः वदति छात्रेषु चत्वारः आधाराः स्युः छात्राणां। प्रथमम् अस्ति एन्क्वैरी। छात्राः स्वयं जानीयुः, विचारणं कुर्युः, किम् अहं पठामि, कुत्र अहं पठामि, कस्मादहं पठामि, किमर्थं पठामि, एतद् विचारणं कर्तुं, एन्क्वैरी कर्तुं तस्य सामर्थ्यं स्यात्। तादृशपरिवेशः विद्यालये शिक्षकैः कल्पनीयः। एन्क्वैरी। द्वितीयम् अस्ति डिस्कवरी। डिस्कवरी वयं जानीमः, चैनल् अपि एकमस्ति दूरदर्शने, डिस्कवरी चैनल्।
गवेषणम् अन्वेषणम् आविष्कारः कथम् इति सः छात्रः जानीयात्। बाल्यावस्थायाम् एव सः एतैः चतुर्भिः गुणैः आधारैः पल्लवितः स्यात्, पुष्पितः भवति, फलितः भविष्यति। तृतीयमस्ति डिस्कशन्, परिचर्चां कुर्यात्, संवादं कुर्यात्। बालकः यावत् संवादं न कर्तुं शक्नोति तावत् पर्यन्तं तस्य मौखिकविकासः न भवति, अभिव्यक्तिकौशलं न भवति। केवलं परीक्षां लिखित्वा प्रमाणपत्रधारी भवति, किमपि मुखे नास्ति, किमपि स्मरणं नास्ति, किमपि वक्तुम् अधिकारः नास्ति, भीतः भवति, मुखे मुखं न स्थापयति, श्रवणं न कर्तुं शक्नोति। तस्य कारणं किं? तस्य तादृशगुणः एव नास्ति। अतः अस्माकं भारतीय छात्रेषु राष्ट्रीयशिक्षानीतेः आधारेण सर्वेपि शिक्षकः स्वस्वस्थरे एतेषां चतुर्णामपि, प्रथममस्ति एन्क्वैरी, द्वितीयमस्ति डिस्कवरी, तृतीयमस्ति डिस्कशन्, चतुर्थमस्ति एनालिसिस्, विश्लेषणं कर्तुं सामर्थ्यं। यत्किमपि सः किञ्चिदपि जानाति, लवं जानाति, तस्य लवस्यापि ज्ञानस्य विश्लेषणं कर्तुं किमर्थम्, एवमेव किमर्थं, कथम् एवम् इति विश्लेषणं कर्तुं सः समर्थः स्यात्। तत् सामर्थ्यम् एकस्मिन् दिने नागच्छति, परिवेशबलेन आगच्छति। तं परिवेशं शिक्षकः कुर्यात्, शिक्षकः निर्मीयात्। अतः प्रथमं शिक्षकेषु एते चत्वारः गुणाः स्युः। एन्क्वैरी कर्तुं शिक्षकाः धीराः स्युः, पुनः डिस्कवरी कर्तुम् अग्रे आगच्छेयुः, डिस्कशन् कर्तुम् आगच्छेयुः। वयं पश्यामः, डिस्कशन् कर्तुं ये आगच्छन्ति ते केचन भाषन्ते, अन्ये सर्वे केवलं श्रोतारः भवन्ति। भवतः न वदामि, अन्यत्र केवलं श्रोतारः भवन्ति। केवलं किमपि उक्तवान्, तस्य बोलना है, उसको बुलाया, बोलेगा, जाएगा, बस। डिस्कशन् नास्ति। डिस्कशन् कृते प्रश्नम् उत्थापयामः, परिवेशं कल्पयामः, तत्र निरुत्तराः भवन्ति। यथा भवान् एकं श्लोकं श्रावितवान्, उत्तरम् उत्तरोत्तरं मौनम्। संस्कृतस्य विषये एष उक्तवान्, सा समा भाषा अत्र नास्ति। का भाषा समा अस्ति इत्युक्ते उत्तरम् उत्तरोत्तरं मौनम्। तथैव अत्र परिचर्चायामपि बहवः दुर्बलाः भवन्ति। इदानीं तद् दौर्बल्यं दूरीकरणीयम्। क्रमशः दौर्बल्यं दूरीकरणीयम्। 30 पर्यन्तं प्रयतन्तां, 40 पर्यन्तं प्रयतन्तां, 40तमे वर्षे अस्माकं भारतम् एकं नवं भारतं स्यात्, विश्वगुरुः स्यादिति तस्य महोदयस्य कल्पना। एवं 4, एवं 5, 9 एतान् वयं परिवेशरूपेण यदि स्वीकुर्मः तर्हि आधुनिकपरिवेशे संस्कृतस्यापि उज्ज्वलं भविष्यं परिदृश्यते। इदानीं संस्कृतभारती अत्यन्तं महत्त्वपूर्णं कार्यं करोति। ये उत्तम विश्वविद्यालयाः कार्यं कर्तुं न शक्तवन्तः, तादृशकार्याणि अपि संस्कृतभारती कृत्वा दर्शयति। अहं सर्वत्र वदामि, नियमित अध्यापकाः, लक्षशः वेतनभोगिनः यत् कार्यं कर्तुं न शक्नुवन्ति, तत् सर्वमपि कार्यं संस्कृतभारत्याः कार्यकर्तारः कृत्वा दर्शितवन्तः, कुर्वाणः एव सन्ति। तत्र कारणं किं? सङ्घटनमस्ति, चिन्तनमस्ति, दिशा अस्ति, पथः अस्ति। तर्हि सर्वे तत्र गच्छन्ति। इदानीं तादृशकार्याणि उत्तम विद्यालयेषु, विश्वविद्यालयेषु, महाविद्यालयेषु अपि आगच्छन्ति। अनन्तरं संस्कृतभारत्याः कार्यकर्तारः भवन्तु, संस्कृतस्य शिक्षकाः भवन्तु, संस्कृतस्य आचार्याः भवन्तु, संस्कृतस्य कुलपतयः भवन्तु, ते सर्वेपि इदानीं संस्कृतस्य रक्षणाय अग्रे आगच्छेयुः। अग्रे आगमनम् इत्युक्ते केवलं शोभायात्रा न,
यात्रा करणीया न तु शोभा, शोभार्थं यात्रा न, यात्रार्थं शोभा स्यात्। यात्रा कीदृशी स्यात्? सुदीर्घा यात्रा। इदानीम् एतस्य परिवेशस्य निर्माणं करणीयमस्ति। आधुनिकपरिवेशः, इदानीम् आधुनिकपरिवेशः इति द्वितीयं किमस्ति? ICT टेक्नालजी आगतमस्ति, सूचना संप्रेषण प्रौद्योगिकयुगः अस्ति इदानीं। तर्हि संस्कृतं ये जानन्ति ते ICT मध्ये दुर्बलाः सन्ति। यः ई पत्रं न जानाति, यावत् न जानाति, पुनः टङ्कनं यः न जानाति, संस्कृतशिक्षकः संस्कृतछात्रः, सः आधुनिकपरिवेशे संस्कृतछात्रत्वेन परिणमितुं न शक्नोति। अतः तेन आधुनिकस्य युगस्य अस्य या आवश्यकता अस्ति, या अपेक्षा अस्ति, टेक्नालजी अस्ति, तस्य टेक्नालजी तकनीकी इत्यस्य अथवा प्रविधिशास्त्रस्य ज्ञानं प्राप्नुयात्। तदानीमेव आधुनिकपरिवेशे संस्कृतं राजावत् राराजते। अतः टेक्निकल ICT अपि आवश्यकमस्ति। ICT इत्यस्य इदानीं बहुविधम्, इदानीं स्मार्ट् क्लास् आगतम्। इदानीं संस्कृतभारत्याः सम्भाषणशिबिरं चलति। सम्भाषणशिबिरं यथा चलति स्म तदानीं तस्य युगः तादृशः आसीत्। शिक्षकः किमपि न लिखति, शिक्षकः किमपि न लेखयति, केवलं वदति, वादयति, पृच्छति, समाधानं स्वीकरोति, केवलं शृणोतु वदतु, शृणोतु वदतु। 10 दिनेषु संस्कृतसम्भाषणं कर्तुं समर्थाः भवन्ति स्म। अनन्तरं कालः परिवर्तितः, कोविड् आगतं, तदानीम् अस्माकं शिक्षणसरणिः परिवर्तिता, आन्लैन् मध्ये पठनं। तदानीमपि संस्कृतभारती न त्यक्तवती, आन्लैन् माध्यमेन अपि सम्भाषणशिबिराणि चालितवती। बहुविध चित्राणि PPT निर्माय दर्शयन्तः, पाठयन्तः। इदानीम् IIT, IIM इत्यादिषु केन्द्राणि सन्ति, केन्द्रसर्वकारेण केन्द्राणि स्थापितानि। अनौपचारिककेन्द्रवत् इदानीं IKS केन्द्रमस्ति, भारतीयज्ञानप्रणाल्याः। रुड्की मध्ये बहुविधकार्याणि इदानीं चलदस्ति। यूनां तत्र प्रोत्साहनमस्ति, युवप्रतिभायाः निर्माणं तत्र जायमानमस्ति, युवप्रतिभायाः सम्माननं जायमानमस्ति, शास्त्रार्थः जायमानः अस्ति। अतः तिसृषु भाषासु प्रावीण्यं सम्पादयितुम् इदानीम् अग्रे अग्रे आगच्छन्तः सन्ति अनेके संस्कृतविद्वांसः। इदानीम् अपि केचन संस्कृतज्ञाः अग्रे नायान्ति, यदि नायान्ति कदापि नागमिष्यन्ति। यतः IKS इति नाम्ना इदानीं यः स्फोटः जातः, तस्मिन् स्फोटे अनेके आधुनिकाः संस्कृतम् अधीयानाः संस्कृते विद्यमानं वाङ्मयम् अधीत्य ते बहुविधं लेखं लिखन्तः, वदन्तः, अन्य भाषासु अनुवादं कुर्वन्तः अग्रे अग्रे चलन्ति। तदानीम् अस्मान् कोऽपि न प्रक्ष्यति। संस्कृतं तु भविष्यति, संस्कृतम् अधिकृत्य संस्कृते विद्यमानं तत्त्वं स्वीकृत्य अनेके उपस्थापनं करिष्यन्ति। वयम् एवमेव मुखम् व्यापाद्य एवमेव पश्यन्तः भवामः। अतः परिवेशः तादृशः अस्ति। अतः तस्य परिवेशस्य अनुगुणम् अस्माभिरपि परिवर्तितव्यम्। अस्माकं शैली परिवर्तनीया, अस्माकं चिन्तनं परिवर्तनीयम्, अस्माकं जिज्ञासा परिवर्तनीया। इदानीं जिज्ञासा केवलं तत्र टेक्नालजी मध्ये अस्माकं दृष्टिः स्यात्। अस्माकं भारतीय ज्ञानप्रणाली का अस्ति इति वयं प्रथमं जानीमहे, वयं न जानीमः। अस्मासु बहवः तादृशाः सन्ति, ये IKS क्या होता है, ये इलु क्या होता है, उसका उत्तरम् आगतम्। इदानीं IKS क्या होता है न जानन्ति, बहवः न जानन्ति। अतः तादृशाः अस्मासु ये दुर्बलाः सन्ति तान् सर्वानपि वयं प्रेरयेम। संस्कृतभारती पक्षतः भवतु, अस्माकं विश्वविद्यालय पक्षतः भवतु, विद्यालये ये शिक्षकाः सन्ति तेषां पक्षतः भवतु। विद्यालये
इदानीं तादृशवातावरणं करणीयम्। इदानीं चत्वारः बिन्दवः ये सन्ति छात्राणां कृते, एन्क्वैरी, डिस्कवरी, डिस्कशन्, पुनः एनालिसिस्, एतत् चतुष्टयं तत्र स्थापनीयमस्ति। एतस्मै चतुष्टयाय वयं कार्यं कुर्यामः। तदर्थं योजना अस्माभिः चिन्तनीया। तत्र गभीरं चिन्तनम् आवश्यकं, तत्र सृष्टिः अपेक्षते, तत्र जिज्ञासा करणीया, तत्र कोलाबरेशन् प्राप्तव्यम्। एतादृशसभा किमर्थम् अत्र गुहायां, किमर्थं वयं छात्राणां मध्ये न नीतवन्तः, किमर्थं एतेषाम् आचार्याणां साधूनाम् अयमेव कार्यक्रमः एकस्मिन् विद्यालये किमर्थं स्थापनीयः। विद्यालये छात्राः पश्येयुः, शृणुयुः, वयं सर्वेपि तान् प्रेरयितुं शक्नुमः। इदानीं वयमेव स्मः, अत्र ये स्मः वयं सर्वेपि कार्यं किञ्चित् कुर्वाणाः एव स्मः। अतः अस्मासु तथा प्रेरणा न भवति, परन्तु तेषु तादृशेषु छात्रसमूहेषु यदि वयं गच्छामः तर्हि उत्तमं भवति। नो चेत् अरण्यरोदनं भवति। तत्रापि भूतले अस्मि इदानीं, वयं तु उपरि भागे न स्मः, इदानीं भूतले स्मः। अस्मात् भूतलात् किं वा चलित वयम् इतः गच्छामः। अतः इतः परम् एतादृशकार्यक्रमः यत्रापि स्थापयन्ति तर्हि समूहे स्थापयन्तु, ओपन् मध्ये स्थापयन्तु, पब्लिक् मध्ये स्थापयन्तु। तर्हि परिवेशः परिवर्तने कदाचित् लाभः भविष्यति इति अहं न वदामि, भवितुं शक्नोति। अतः आधुनिकपरिवेशः सुमहान् परिवर्तितः अस्ति। अस्मिन् परिवर्तिते परिवेशे संस्कृतस्य भविष्यम् अत्यन्तम् उज्ज्वलमस्ति। परन्तु अस्माकं संस्कृतशिक्षकाणां समर्पणबुद्धिः, अस्माकं संस्कृतशिक्षकेषु ते पञ्चबिन्दवः आदिष्टाः स्युः, तदानीं वयं किमपि कर्तुं शक्नुमः इत्युक्त्वा विरमामि। धन्यवादः।